एते स्थावरादिभावं प्राप्ताः ये दुःखभोगार्थमेव स्थावरादिभावं विरिह्यादिभावं वा प्राप्ताः भवन्ति ते देहाद्देहान्तरं गच्छन्तः तदानीं सविज्ञाना एव भवन्ति। तत्र सविज्ञानो भवति, सविज्ञानमेव अन्ववक्रामति इति श्रुतिः उदाहृता पूर्वम्। इदानीं तदेव कथयति, यद्यपि उपसंहृतकरणाः सन्तः, करणानि सर्वाण्यपि उपसंहृतानि तस्य जीवस्य, तथापि देहान्तरं गच्छन्ति, तथापि स्वप्नवत् देहान्तरप्राप्तिनिमित्त कर्मोद्भावितवासनाज्ञानेन स्वप्नवत् स्वप्ने अयं देहः नैव चलति, नैव अनुभूयते, परन्तु स्वाप्निकदेहः कश्चन उपलब्धः। तद्वत् अत्रापि तत्तु वासना परिणामः स्वप्ने। इदानीं स्वप्नवद्देहान्तरप्राप्तिनिमित्त कर्मोद्भावितवासनाज्ञानेन देहान्तरप्राप्तये निमित्तं यत् कर्म, तादृश कर्मोद्भावितवासनाज्ञानेन कर्मणा उद्भावितं यद् वासनाज्ञानं संस्कारः वासनात्मकं ज्ञानं यद्भवति तेन विशिष्टाः सविज्ञानाः। तादृशवासनाज्ञानेन विशिष्टाः सविज्ञाना एव देहान्तरं गच्छन्ति। किमुक्तमनेन इत्युक्तौ ये अनुशयिनः आगच्छन्ति तदपेक्षा वैलक्षण्यम् एतेषाम् उक्तम्। अनुशयिनस्तावत् यद्यपि उपसंहृतकरणाः सविज्ञानाः न भवन्ति, संपिण्डितकरणग्रामाः लोकान्तरं वा देहान्तरं वा गच्छन्ति इत्युक्तौ तेषां सविज्ञानत्वं नास्ति। दुःखभोगार्थमेव स्थावरादिजन्मभावं प्राप्तानां जीवानां तु सविज्ञानवत्वम् एवं भवति इति वैलक्षण्यं तत्र अधीतं। तथा न भवति भो, ये तथा गच्छन्ति सर्वेषामेव समानं स्यात्। सविज्ञानमेव अन्ववक्रामति इति श्रुतिः तत्र अनुशयिनामिति अथवा स्थावरान्तिमिति भेदः नास्ति। प्रकरणं यद्यपि तेषां नवम् इत्यादिकम् अस्ति, तत्र सविज्ञानमेव शब्देन ये गच्छन्ति देहान्तरं ते सविज्ञानमेव अन्ववक्रामति इत्यादि श्रुतिः। केवलम् एतेषामेव इति वैलक्षण्यार्थम् इदं वाक्यं न। तथा वैलक्षण्यं कथं भवति? एतेषां सविज्ञानम् अनुशयिनाम् अविज्ञानं मूर्छिता इव इति भेदः अस्ति इति वा? एवं, यतोहि एते तावत् स्थावरादिभावं किमर्थं प्राप्ताः? गमनार्थं न प्राप्ताः, ये भोगार्थमेव प्राप्ताः। ये तावत् अत्यन्तं पापिष्ठाः स्थावरादिजन्म प्राप्नुवन्ति, स्थावरादिजन्म परिसमाप्य देहान्तरं यदा प्राप्नुवन्ति ते सविज्ञानाः भवन्ति। यतोहि तेषां लोकान्तरगमनं यत्र अस्ति तत्र तेषां सविज्ञानवत्वं नास्ति। गमनं कुत्र अस्ति? अनुशयिनामेव गमनमस्ति। एतेषां तु गमनं नास्ति, तत्र ऋह्यादिकं जन्म पुनः जन्मान्तरं प्राप्नुवन्ति इति कृत्वा एतेषामेव सविज्ञानवत्वम् इति अर्थः भाति मम। तत्र मम एकः संशयः। सविज्ञानवत्तं नाम गते जन्मनि मया एवं कृतम्, अतः इदानीम् अस्मिन् जन्मति एवम् अनुभूयते इति ज्ञानं भवति इत्यर्थो वा? सविज्ञानत्वं नाम सविज्ञानत्वं नाम तत्र किं वक्तव्यं? साधारणरूपेण मया यत् कर्म क्रियते अथवा यदनुभूयते इत्यादि विषये ज्ञानवान् भवति तावदेव। एवञ्च तेन पश्चात्तापः अनुभूयते इति वक्तुं शक्यते वा? पश्चात्तापः कदाचित् स्यात्, तदेव वासनावस्थायामपि तथा अनुभूयते खलु कथञ्चित् स्वप्ने। कथञ्चित् स्वप्ने अनुभूयते, स्वप्नवैलक्षण्यं दृष्टान्ते पूर्णं साम्यं तु न भवति खलु दृष्टान्ते। तथापि तत्र अग्रे एकं वाक्यमस्ति, तथा अर्चिरादिना धूमनादिना च गमनं स्वप्ने इव उद्भूतविज्ञानेन इति वाक्यमस्ति। तेषामपि गमनं
प्रत्यागमनकाले विज्ञानं नास्ति तावदेव तेषामपि एतेषामपि यत्र यत्र शरीरं प्रति गमनं तत्र सविज्ञानमेव अन्ववक्रामति किन्तु अनुशयिनां भवदुक्तं समीचीनं प्रत्यागमनकाले तेषां विज्ञानं नास्ति अत एव गरुडपुराणेपि इदमुच्यते ये तावत् जीवाः मृताः लोकान्तरं गच्छन्ति स्वगृहीय जनान् सर्वानपि पश्यन्तः गच्छन्ति ये तत्र जनाः रुदन्तः सन्ति पुत्रपत्नी प्रभृतयः तान् सर्वान् पश्यन्नेव गच्छति सः सविज्ञानवानेव गच्छति गमनावसरे इति गरुडपुराणे उच्यते अतएव रोदनं यदि क्रियते तेषां मुखे तेषाम् अश्रुपातः भवति अतः रोदनं न कर्तव्यम् इत्यपि अभिधीयते क्षुत्पिपासाभ्यां बाधितोऽपि भवति इत्यस्ति क्षुत्पिपासाभ्यां बाधितोऽपि भवति इति एवं सविज्ञानवत्तम् इत्यस्य केवलं संस्कारवान् इति वा वासनाविज्ञानवान् अत्र गमनम् इति कथनेनैव आगमने नास्ति इति अर्थात् सिद्ध्यति लब्धवृत्तिकर्मनिमित्तत्वात् गमनस्य एवञ्च अत्र युक्तिः एवम् उभयत्र इयं युक्तिः समाना यत् कर्म फलदानाय उन्मुखं भवति तत्कर्मणा तत्र वासना उद्भाविता भवति इति कृत्वा तादृशवासनावासितत्वं सविज्ञानत्वम् इति न तथा अनुशयिनां व्रीह्यादिभावेन जाता पश्यन्तु अत्रैव अस्ति न तथा अनुशयिनां व्रीह्यादिभावेन जातानां सविज्ञानमेव रेतसिज्ञोषिदेहसम्बन्धे उपपद्यते तादृशसविज्ञानवत्तं तेषाम् अनुशयिनां नास्ति मूर्छिता इव तिष्ठन्ति इत्यस्ति किल एवं भाष्यकारः लिखन्ति किल सम्पिण्डितकर्णग्रामाः इत्येव कथयन्ति न हि व्रीह्यादिलवनकण्डनपेषणादौ च सविज्ञानानां स्थितिरस्ति बाधा पीडा भवति एवं पीडा भवति खण्डनेन ಬೇಯಿಸಿದ್ರೆ ಅವರಿಗೆ ಪೀಡೆ ಆಗೋದಿಲ್ವೇ तत्र धान्यानि तत्र पच्यन्ते यदा तेषामपि कदाचित् पीडा स्यात् सविज्ञानवत्वे अतः अनुशयिनां तादृशं सविज्ञानवत्वं नास्ति नास्ति अत एव मनुष्यैः भक्षितत्वेपि तेषां पीडा न भवति मनुष्यशरीरं सः प्रविशति तद्वारा भोगोऽपि भवति इति अर्थात् आगच्छति तेषां न स्थावरजन्म ये प्राप्नुवन्ति तेषां न ते ततः निर्गमनकाले गमनस्य पुनः गमनकाले स्थावरजन्मकाले स्थावरजन्म प्राप्तानां तु शरीरत्यागानन्तरं तेषां सविज्ञानवत्वं वक्तव्यं किल यतोहि देहान्तरप्राप्तिरेव तेषां लोकान्तरगमनं नास्ति सविज्ञानवत्वमेव वक्तव्यम् इयमेव युक्तिः तत्रापि समाना किन्तु तदा इन्द्रियं नास्ति इति स्वप्नवासनावत् इत्युक्तं किल स्वप्न इन्द्रियाणि न सन्ति तदानीं कथं तिष्ठति तच्च जन्म समाप्तमिति वा वासना इति तदेकं शरीरं भवति इदानीं व्रीह्यवादिरूपी शरीरे तिष्ठति तर्हि तस्य कर्तनं जातं धान्यानां तावता सः धान्यं तु नष्टम् इदानीं धान्यं इदानीम् आम्रफलं वृक्षः तदेव भवति खलु वृक्षं सत्यं तत् समाप्तं पुनः जन्मान्तरगमने ततः जन्मान्तरगमने सविज्ञानो भवति ततः जन्मान्तरगमने इदानीं धान्यं जातं पुनः धान्यं जातं नाम धान्यं तस्य जन्म न सस्य जन्म गतं धान्यम् अन्यस्य जन्म इदानीं ये आम्रफलानि भवन्ति वृक्षः स्थावरः तथैव तिष्ठति खलु पिता पुत्रस्य जन्म नाम पितुः जन्म अन्यत् पुत्रस्य जन्म अन्यत् तद् समानं न सत्यं तथैव सस्यरूपं जन्म अन्यत् तत्र धान्यमस्ति किल तद् अन्यत् जन्म सत्यम् इदानीं धान्यरूपं कश्चित् तत्र प्राप्तवान् धान्यरूपं न प्राप्नोति सस्यरूपमेव प्राप्नोति सर्वदा सस्यरूपं प्राप्तमेव स्थावरं जन्म साक्षात् धान्यरूपत्वं नागच्छति किल इदानीं तत्र प्राप्त्या एव ततः धान्यरूपत्वं प्राप्नोति सत्यं तद्धान्यं च भक्षितं मनुष्यैः काकतालीयवशात् रेतोरूपत्वं प्राप्नोति पुनः मनुष्यजन्म भवति
तत्र अनुशयी तिष्ठति धान्यरूपे तावत्पर्यन्तम् अनुशयी तत्र तिष्ठति सः विज्ञानरहितः यद्यपि धान्यादिकं जन्म इति उच्येत तर्हि तस्यापि यदा पेषणादिकं भवति तज्जन्म नश्यति इत्येव तदेव उक्तं तदानीं तस्य जन्म नष्टं भवति साधु इदं प्रश्नम् एकेन पृष्टं रोस् कटिङ्ग् इति भवति किल तत्र जीवः अस्ति इति वयं विश्वस्मः किन्तु तत्र कृन्तनं कृत्वा अन्यदपि अवरोहणाय भूम्यां स्थापयामः तत्र अन्यो नूतनजीवः आगच्छति इति वक्तव्यम् एव यतोहि तद् अवरोहति कदा तदागच्छति कस्मिन् क्षणे आगच्छति इति वक्तुं शक्यते वा अथवा कदा कस्मिन् इति न कृन्तनसमये एकस्मिन् शरीरे अनेके जीवाः तिष्ठन्त्येव अस्माकं शरीरेपि कोटिशः जीवाः तिष्ठन्ति कश्चित् जीवः प्ररोहते कश्चित् तथैव तिष्ठति तत्र एतेषां पुनः शाखेनैव पुनर्जन्म भवति तेषां किल शाखाजन्म किन्तु बृहदारण्यके अस्ति वृक्षान् छेदने ते प्ररोहन्ति मनुष्यस्य न प्ररोहन्ति वृक्षाणां तथा न शाखां जीवो जहाति तृतीयां जहाति तथा शिष्यति तृतीयां जहाति तथा शिष्यति सर्वं जहाति सर्वशिष्यति सत्यं न तत्र याज्ञवल्क्यप्रश्ने कस्मान् मूलात् प्ररोहति इत्यस्य तत्र अस्ति किन्तु तत् विज्ञानमानन्दं ब्रह्म प्राज्ञेन आत्मना सम्परिष्वक्तः इत्यस्ति किल तथैव प्राज्ञेन आत्मना जीवः सः तिष्ठति विद्याकर्मणि पूर्वप्रज्ञा च समन्वारभेते आपः पञ्चभूताः अपि सूक्ष्मतया तदनुगच्छन्ति जन्मान्तरं भवति यद्यपि सूक्ष्मं शरीरमात्रं गच्छति इति वदामः सापि सूक्ष्माः भूतसूक्ष्मे कारणशरीरं तु भवति कारणशरीरं सूक्ष्मशरीरं तदा एकस्मिन् कारणशरीरमिति न बहवः जीवाः सन्ति अस्माकं भाष्यकारः द्विविधं शरीरं स्थूलं सूक्ष्मञ्च कारणेन विद्या इति शरीरमिति उच्येत तत्र अस्माकं शरीरशब्देन उच्यमाने दोषः नास्ति सामान्यतः ज्ञातं दृष्टं तदे स एव मन्त्रः पुनः उपदेशसाहस्र्यां भाष्यकारैरेव अन्यथा व्याख्यातम् अत्र कारणशरीरम् अव्रणम् अच्छाय तत्र दृष्टम् अधीतञ्च किन्तु स एव मन्त्रः अन्यथापि व्याख्यातः अस्माकं भाष्याणां परस्पर अविप्रतिपत्ति न्याये सूत्रभाष्यं परमं प्रमाणमिति स्थितिः सूत्रभाष्ये तावत् द्विविधं शरीरं स्थूलं सूक्ष्मञ्च वृत्तिकाराणां मतस्य अनुवादकाले न अनुवादकालेपि पश्यतु क्षम्यतां पूर्वपक्षस्य अनुवादकालेपि सर्वथा पूर्वपक्षं दुष्टमिति नास्ति यतः अन्ये पुनर्वर्णयन्ति इत्येव आरम्भः अस्ति अस्तु नाम सर्वथा अन्ये पुनर्वर्णयन्ति सर्वत्रापि विरोधः वा अन्यत्र दर्शयामि अत्र सर्वत्र विरोधः अवधानः सर्वत्र विरोधः इति न निर्णयस्थले पूर्वपक्षस्य निर्णयः स्वीक्रियते वा निर्णयः नास्ति खलु अनुवादकाले इति वदति तदेव उच्यते त्रिविधं शरीरं किमपि अस्ति कुत्रापि नास्ति कुत्र अस्ति त्रिविधं शरीरं भाष्ये कुत्रापि नास्ति शुद्धमिति पदेन भाष्ये वर्तते तदेव उक्तं स एव मन्त्रः अत्र यथा व्याख्यातः उपदेशशास्त्र्यां भवतु नाम भाष्ये अस्ति इत्यतः सः स्वीकर्तव्यः सूत्रभाष्यं केवलं स्वीकरणमस्ति वा कुत्रापि उपनिषद्भाष्यं विहाय क्षम्यताम् अत्र मम द्विधा निर्णयः एकस्तु यत्र अनुभवगम्यो निर्णयः अनुभवेनैव प्रतिपाद्यते यत्र तु शास्त्रमात्र इदानीं जन्मान्तरगमने शास्त्रमात्रं प्रमाणं भवतु इदानीम् आहत्य निर्णयः एवं भाष्यत्रयमपि प्रमाणं उपनिषद्भाष्ये शुद्धपदस्य कारणशरीरमिति भाष्यकारैः एव दत्तमिति कारणतः कारणशरीरं भाष्यकारैः अङ्गीकृतमिति स्वीकुर्मः तावदेव तत्र विवदामि व्यक्तिगत अभिप्रायः भिन्नः अत्रापि त्रिविधं नास्ति अवधानिनः व्यक्तिगतः अभिप्रायः भिन्नः पूर्वप्रज्ञा समारम्भः अश्वत्थनारायण अवधानिनः व्यक्तिगतः अभिप्रायः भिन्नः अग्रे गच्छामः कारणशरीरं भाष्यकारे स्वीकृतम् अतः स्वीकुर्मः भवन्तः त्यजन्तु चिन्ता नास्ति तत्र किन्तु भाष्यकारे स्वीकृतमिति स्वीकरणीयम् अस्माभिः भवन्तः त्यजन्तु अग्रे गच्छामः विषयः भिन्नः ननु चन्द्रमण्डलादप्यवरोहताम्
न हि व्रीह्यादिलवनखण्डनपेषणादौ च सविज्ञानां स्थितिरस्ति युक्तं ननु चन्द्रमण्डलादप्यवरोहतां देहान्तरगमनस्य तुल्यत्वात् जलूकावत् सविज्ञानत एव युक्ता पुनः तदुपरि शङ्का चन्द्रमण्डलाद् अनुशयनाम् अवरोहतां तावत् सविज्ञानवत्वं नास्तीति यदुक्तं तदुपरि आक्षेपः पूर्वपक्षिणा तेषामपि सविज्ञानवत्वम् उच्यतां का क्षतिः तथा सति घोरो नरकानुभवः इष्टापूर्ताधिकारिणां चन्द्रमण्डलादारभ्य प्राप्तः यावत् ब्राह्मणादिजन्म तथा च सति अनर्थायैव इष्टपूर्ताद्युपासनं विहितं स्यात् श्रुतेश्च अप्रामाण्यं प्राप्तं वैदिकानां कर्मणाम् अनर्थानुबन्धित्वात् अत्र किमुच्यते तथा सति अर्थात् तथा सति इत्युक्तौ जलूक तृणजलूकावत् सविज्ञानवत्वं तत्र अनुशयिनामपि प्रत्यागमनकाले यदि प्रत्यागमनकाले स्यादिति अङ्गीक्रियताम् इति चेत् अङ्गीक्रियते चेत् तथा सति घोरो नरकानुभवः घोरः नरकानुभवः तत्र कुत्र व्रीह्यादिजन्म खण्डन दुःखानुभवः इति नरकानुभवः नाम नरकस्य अनुभवः इति न नरके यथा दुःखानुभवः तथा प्रत्यागमनकालेपि दुःखानुभवो भविष्यति कस्य कर्मणः फलं भवति न येन चन्द्रमण्डले भोगान् तस्यैव कर्मणः तात्पर्यम् इदं भवति चन्द्रमण्डलात् अवरोहतां सविज्ञानवत्वं भवतु इति आक्षेपः सविज्ञानवत्वे सः ज्ञानं प्राप्नोति ससंज्ञः एव भवति चेत् धान्यादिभावं वा अथवा स्थावरादिभावं वा प्राप्तस्य तत्र दुःखानुभूतिः स्यात् सा च दुःखानुभूतिः नरकः इति वक्तुं शक्यते नरकसदृशे स एव नरकानुभवः इष्टापूर्तादिकारिणां चन्द्रमण्डलादारभ्य प्राप्तः चन्द्रमण्डलं परित्यज्य यदा भुवं प्रति आगच्छति मध्ये मार्गं नरकानुभवः अर्थात् किं जातम् इष्टाधिकारी यः भवति इष्टापूर्तदत्तादिकं कृत्वा एतादृशघोरनरकानुभवः भवति चेत् मार्तु इष्टाधिकरणं चन्द्रमण्डलम् अधिरुह्य आगमनकाले एतादृशदुःखं किमर्थम् इष्टाधिकरणं यागाद्यनुष्ठानमेव मास्तु इति चन्द्रमण्डलादारभ्य प्राप्तः यावत् ब्राह्मणादिजन्म यदि यावत्पर्यन्तं न प्राप्यते तावत्पर्यन्तं तस्य दुःखानुभवः नितराम् तथा च सति अनर्थायैव इष्टापूर्ताद्युपासनं विहितम् इष्टापूर्तादिकं तत्र विहितमस्ति इष्टापूर्तं दत्तम् इत्यादिकं सर्वमपि यत् शास्त्रविहितम् अनर्थाय एव भवति विहितं शास्त्रविहितम् अनर्थाय तर्हि शास्त्रस्य अप्रामाण्यम् अन्ततो गत्वा शास्त्रे अप्रामाण्यबुद्धिः स्यात् तदेव श्रुतेश्च अप्रामाण्यं प्राप्तं वैदिकानां कर्मणाम् अनर्थानुबन्धित्वा इष्टापूर्तादि वैदिकानि कर्माणि अनुष्ठाय अनुशयी इति यदा प्रत्यवरोहति तद्दशायां दुःखानुभवं प्राप्नोति इत्यतः अनर्थाय एव भवति इति कृत्वा शास्त्रचोदितकर्मणाम् अनर्थानुबन्धित्वम् अनर्थ अनुबन्धित्वं नाम अनर्थ सहयोग इति चेत् न वृक्षारोहणपतनवद्विशेषसम्भवः तत्र वृक्ष आरोहणं भवति पतनञ्च भवति तत्र किं भवति देहाद्देहान्तरं प्रतिपित्सोः लब्धवृत्तित्वात् कर्मणा उद्भावितेन विज्ञानेन सविज्ञानत्वं युक्तम् इदानीं देहान्तरप्राप्तिकाले इमं देहं परित्यजति देहान्तरं प्राप्तव्यं भवति देहान्तरं लोकान्तरे वा स्यात् अथवा अत्रैव देहान्तरं स्यान्नाम परन्तु तदर्थं गमनं यदस्ति गमनावसरे तस्य सविज्ञानत्वं कर्मणो लब्धवृत्तित्वात् देहान्तरं प्रतिपित्सुः सामान्यो न्यायः सामान्यो न्यायः देहान्तरं प्रतिपत्सोः पूर्वपक्षिणः वाक्यमिदं
पूर्वपक्षिणो वाक्यं कर्मण उद्भाविते न वृक्षारोहणपतनवद् यदि वृक्षारोहणपतनवद् भवति इति सिद्धान्तो नाम अग्रे सिद्धान्तः उच्यते सविज्ञानत्वं युक्तं कस्य अनुशयनापि तथा भवेत् यः केवलं तिर्यक् प्राप्नोति तस्य तु देहान्तरप्राप्तौ सविज्ञानत्वं युक्तम् इति सिद्धान्तः किल एवम् किन्तु वृक्षारोहण श्रुतेश्च अप्रामाण्यं प्राप्तमिति पूर्वपक्षिणः तावत्पर्यन्तं पूर्वपक्षं भवति तथा न भवति कर्मणां वैदिकानां कर्मणाम् अनर्थानुबन्धित्वात् तावत्पर्यन्तं पूर्वपक्षः आरब्धे किल वृक्षारोहणपतनवद्विशेषः अस्ति कुत्र अयं विशेषः कस्मिन् अनुशयिनां वा अथवा निरनुशयिन केवलं स्थावरादिजन्म लब्धवतां वा अनुशयिनामेव गमने अनुशयिनां न दृश्यादिभावं प्राप्तानामेव विशेषः अस्ति कुतः इत्युक्तौ पश्यन्तु देहात् देहान्तरं प्रतिपित्सोः सः देहात् इदानीं स्थावरादिदेहं प्राप्तवान् स्थावरादिदेहं प्राप्तस्यैव तद्देहपरित्यागसमये सः सविज्ञानः अग्रिमवाक्यं पठतु पश्यामि मया कदाचित् अनुपपत्तिः स्यात् तदनन्तरं अग्रिमवाक्यं पठित्वा विव्रियताम् प्रतिपित्सोः कर्मणो लब्धवृत्तित्वात् कर्मणा उद्भावितेन विज्ञानेन सविज्ञानत्वं युक्तं वृक्षाग्रम् आरोहत एव फलं जिघृक्षो यथा तथा अर्चनादिना गच्छतां सविज्ञानत्वं भवेत् धूमादिना च चन्द्रमम् आरुरुक्षतां न ततः चन्द्रमण्डलात् अवरुक्षतां तथा अनुशयिनामेव पततां सचेतना सत्यं न दृष्टान्तस्तु अनुशयिनामेव इदानीं स्थावरजन्मं जन्म ये प्राप्नुवन्ति तेषां विषये संशयो नास्ति सविज्ञानत्वमस्ति एवमेव एतेषां तु अनुशयिनां तु गमनकाले अस्ति आगमनकाले नास्ति तदेव प्रतिपादनीयं वृक्षाग्रदृष्टान्तः वृक्षम् आरोहतो यथा सविज्ञानत्वं भवति पतनकाले अचेतनत्वं स्यात् तथा इति एवं अतः अनुशयिनामेव इति अनुशयिनामेव दृष्टान्तः अयम् अग्रिमवाक्यं पठतु न तथा चन्द्रमण्डलात् अवरुक्षतां वृक्षाग्रादिव पततां सचेतनत्वं परन्तु अत्र संशयः मम अस्ति वृक्षाग्रात् पततां चेतनत्वं स्यादिति सचेतनत्वं नास्ति इति अत्र उच्यते न दृष्टान्तः तथा चन्द्रमण्डलात् अवरुक्षतां वृक्षाग्रादिव पततां सचेतनत्वं नास्ति न दृष्टान्तः अस्मिन् वाक्ये व्यतिरेकदृष्टान्तो वा समानदृष्टान्तो वा समानदृष्टान्तः न वृक्षम् अवरोधाम् अज्ञानं भवति पतताम् इत्युक्ते अवरोधमिति न उक्तम् अकस्मात् पतति वा अज्ञात्वा पतति इति यतोहि उत्तरत्र एवं भवति तत्र वाक्यसमन्वयः यदा क्रियते तदा स्पष्टं भवति ये अनुशयिनः चन्द्रमण्डलम् अधिरोहन्ति तदा सचेतनत्वं सविज्ञानवत्वम् उच्यते अवरोहणकाले तेषां तत्र विज्ञानवत्वं नास्ति स्थावरादिभावं प्राप्नुवन्ति केवलं तेषां सचेतनत्वं नास्ति संपिण्डितकरणग्रामत्वात् अतः तेषां तथा परन्तु एतेषां ये स्थावरादिभावमेव कर्मणः फलभोगरूपेण प्राप्तवन्तः तेषां सचेतनत्वमस्ति देहात् देहान्तरप्राप्तिकाले सचेतनत्वं तेषामस्ति यथा इत्यत्र उदाहरणं आरोहणं वृक्षाद्यारोहणम् अनुशयिनाम् इदानीम् अनुशयिनां वा तेषां वा उभयेषामपि वृक्षाग्र आरोहणदृष्टान्तः अनुशयिनामेव आरोहणं कस्य भवति न एकदेशः न वृक्षादपि तदेव न अकस्मात् पतन अज्ञात्वा पतन्ति न जानन्ति खलु एते न पतन्ति अनुशयिनः न पतन्ति तत्र दृष्टान्तः अनुशयिनान्तो अवरोहणं तु क्रमः उक्तः अनुशयिनः न एते स्थावरं जन्म प्राप्तवान् ते न पतन्ति अतः वृक्षादृष्टान्तः तेषाम् आरोहणमिव यथा स्थावरजन्म हीनं मनुष्यजन्म ततो उत्तमं
यथा मनुष्यजन्मात् उत्तमं लोकं गच्छति सविज्ञानं देहाद्यान्तं तत्र प्राणिनां अस्तु अस्तु अत्र एव विभज्य स्वीकृत्य भाति देहाद्देहान्तरं प्रति दिक्सो इति सर्वेषां समानं वृक्षाग्रमारोहितु केवलं मनुष्यैनां तेषां सत्यं दृष्टान्तदार्ष्टान्तिकयोः कस्मिन् अंशे साम्यमस्ति इति तद् द्रष्टव्यं किमर्थम् अयं दृष्टान्तः दत्तः वृक्षाग्र आरोहणं कुर्वतः सचेतनत्वम् अस्ति इति वयम् अनुभवामः आरोहणकाले सचेतनत्वमस्ति वृक्षाग्रात् पतनकाले कथं पतति अचेतनत्वादेव पतति नो चेत् अवरोहति पतति इति प्रयोगः अस्ति पतति इति प्रयोगेन अचेतनवत्वादेव सः पतति यथा एवं तत्र अनुशयिनाम् अचेतनत्व अविज्ञानवत्वादेव ते नीयन्ते अन्यत् नो चेत् नीयन्ते इत्येव दृष्टान्तदार्ष्टान्तिकयोः सामञ्जस्यं आतिवाहिकान् प्रत्यानयन्ति ते स्वकर्मणा प्रेरिता आगच्छन्ति गमनकाले आतिवाहिकाः नयन्ति आनयन्ति आगमनकाले नास्ति आगमन प्रत्यागमनकाले आतिवाहिकानां कार्यं नास्ति पतनमेव तावदेव पतनं ततः प्रेरिताः स्वकर्मणा प्रेरिताः प्रत्यागच्छन्ति गमनकाले आतिवाहिकाः ಕಲ್ಲನ್ನು ತೊಗೊಂಡು ಪರ್ವತದ ಮೇಲೆ ಇಟ್ಬಿಟ್ಟು ಕೆಳಗೆ ಬಿಟ್ಬಿಟ್ರೆ ತೊಗೊಂಡೋಗ್ಲಿಕ್ಕೆ ಕುತ್ರಚಿತ್ ಸ್ವರ್ಗಾತ್ ಏತೆ ಬಹಿಃ ತಳ್ಳಿಬಿಡ್ತಾರೆ ಅಂತ ಆ ಥರ ಕೂಡ ಒಂದು ಇದೆ ಅಲ್ವಾ ಸ್ವಾಗತಪೂರ್ವಕಂ ನಯಂತಿ आरोहणकाले अस्ति अवरोहणकाले नास्ति स्थावरजन्मप्राप्तानां तु आरोहणमपि नास्ति सविज्ञानत्वं नाम सविज्ञान यथा स्वप्नवासनामय ज्ञानमिव स्पष्टं ज्ञानमिति न सत्यं सत्यं तथा अर्चिरादिना गच्छतां सविज्ञानत्वं भवेत् धूमादिना च चन्द्रमण्डलम् आरुरुक्षताम् आरोहणकाले सविज्ञानत्वं स्यात् न तथा चन्द्रमण्डलात् अवरुरुक्षतां वृक्षाग्रादिव पततां सचेतनत्वं वृक्षाग्रादिव पततां यथा अचेतनत्वं तद्वद् पतताम् अनुशयिनाम् अचेतनत्वमेव तदा दृष्टान्तदार्ष्टान्तिक समन्वयः भवति यथा च अचेतनं तु कीदृशम् इति चेत् यथा आरोहणकाले अहं वृक्षस्य आरोहणं कुर्वन्नस्मि इति जानाति पतनक्षणे जानीयात् मया गमनेन अयं देशः प्राप्यते इति आरोहणकाले भवति अवरोहणकाले तु पतनकाले तु तादृशं ज्ञानं भवति अहं कुत्र पतामि कुत्र गच्छन् अस्मि पतामि इति तु जानाति पतामि इति तु जानाति अवश्यं जानाति कुत्र इति तु न जानाति पतामि स्थितोऽस्मि कस्यां दिशि कदाचित् पतामि इति न जानाति अचेतनत्वम् इति मूर्छावस्था न इति मूर्छितावस्था अस्ति अग्रिमवाक्ये मूर्छा इति यथा च तत्र उच्यते यथा च मुद्गराद्यभिहतानां तदभिघातवेदनानिमित्त सम्मूर्छितप्रतिबद्धकरणानाम् इदानीं मूर्छा आगच्छति मूर्छायां हेतुः भवति मुद्गरपातः तदभिघातेन तदभिघातजनितवेदनानिमित्तसम्मूर्छितेन प्रतिबद्धकरणानि यस्य तादृशस्य सर्वाणि करणानि प्रतिबद्धानि कार्यं न कुर्वन्ति अभिघातजनितसम्मूर्छितत्वात् तस्य स्वदेहेनैव देशात् देशान्तरं नीयमानानाम् अस्यैव देहात् देशात् देशान्तरं प्रति नीयते सः न जानाति तद्वत् विज्ञानशून्यता दृष्टा तथा चन्द्रमण्डलात् मानुषादिदेहान्तरं प्रत्यवरुरुक्षताम् अनुशयिनां चन्द्रमण्डलात् ये तत्र अवरोहन्ति तेषां स्वर्गभोगनिमित्तकर्मक्षयात् चन्द्रमण्डले भोक्तव्यं फलं यद्वर्तते तद्दायकस्य कर्मणः क्षयात् मृदित अब्देहानाम् अब्देहः तत्र भोगार्थम् आरब्धः लीनः तेषां प्रतिबद्धकरणानां प्रतिबद्धानि करणानि यस्य तादृशानां तावत् सचेतनत्वं नास्ति दृष्टान्तद्वयं दत्तम् अथ द्वितीयदृष्टान्ते मूर्छा उदाहृता
प्रथमदृष्टान्ते वृक्षात् अवरोहणं तत्तु आरोहणकाले सचेतनत्वविषये सदृष्टान्तः, अवरोहणकाले अचेतनत्वविषये मुद्गरपातादिदृष्टान्तः। किन्तु इदानीं मूर्छावस्थायाः पतनकालस्य कश्चन भेदस्तु वर्तते एव। मूर्छावस्थायां तु सुतरां तथा न, तत्र एकं कथयामि। दृष्टान्तदार्ष्टान्तिकयोः कस्मिन् अंशे साम्यं, सर्वांशे साम्यं दृष्टान्तदार्ष्टान्ते नास्ति। अत्र अचेतनत्वांशमात्रं साम्यं स्वीक्रियते। मुद्गरपातादिना अचेतनत्वम् अस्ति। वृक्षात् पतति कः? सचेतनः किमर्थं पतति? न, किन्तु अहं पतन्नस्मि इति जानाति, नैव जानाति वा? तादृश उदाहरणं न इदं। तत्रैव मूर्छितः सन् पचते, न किन्तु ಆರುಹ್ಯ ಮೂರ್ಛಿತ ಸನ್ ಪದ್ಧತಿ ಇದೆ ಈಚೆ ಹದ್ದವನಿಗೆ ಮೂರ್ಛೆ ಬಂದ್ಬಿಡುತ್ತೆ, ಬಿಡ್ಬಿಡ್ತಾನೆ ನಾವು. ಹಾಗೆ ತಗೋಬೇಕು ಅಂತ ಆ ಥರದ ವಿಷಯ ಇದೆ. ಅಚೇತನತ್ವ ನಾಮ ತಾದೃಶಂ ಸಹ ಸ್ವತಂತ್ರಃ ನ ಭವತಿ, नो चेत् अचेतनत्वं कथं? सः सर्वदा सचेतन एव. ಭಯ ಭಯ ಭಯದಲ್ಲಾಗ್ಬಿಡುತ್ತೆ. ಅಕಸ್ಮಾತ್ ಜನ ಹಿಡ್ಕೊಂಡು ಇದಿದೆಯಲ್ಲ ಇಂಗ್ಲೀಷಲ್ಲಿ तदानीं पतामीति जानाति, एवं चेत् न जानाति। तावत् दूरं गत्वा यत्र दृष्टान्तद्वयमस्ति, वृक्षात् अवरोहणमिति एकं, मूर्छावस्था अपरा, मुद्गरपातादिना वैषम्यमस्ति। वृक्षाक्रम्य आरूढः तत्र मूर्छागतः ततः पतति इति तु परस्परं योजनं भवति दृष्टान्तद्वयस्य। उभयत्रापि मूर्छित इव इत्यत्र समानो दृष्टान्तः। दृष्टान्तद्वयमस्ति, उभयत्रापि किं किं साम्यम् अपेक्षितं? समानं साम्यं वा विलक्षणं साम्यम्? अभिज्ञानवत्वं पतताम् अभिज्ञानम्। अतः पतनकाले यादृशं भवति, मूर्छावस्थायां तादृशं भवति। प्रतिबद्धकरणत्वम् उभयत्र समानो अंशः। प्रतिबद्धकरणत्वं कदा भवति? मूर्छादशायां यथा वृक्षाग्रात् पततः अपि प्रतिबद्धकरणत्वं तु समानं। तत्र निमित्तं किं? कदाचित् मूर्छापि स्यात् अथवा मुद्गराभेदः स्यात्। वृक्षाग्रात् पततां प्रतिबद्धकरणत्वं तदेव तु कार्यं कुर्वन्ति एव किल तदानीमपि। पतनकाले ग्रहीतुं केवलं पतताम् इत्युक्तौ सचेतनाः कदाचित् पतन्ति, भूमौ पतित्वा कदाचित् मूर्छा स्यात्, भूमौ पतित्वा आक्रोशनं कुर्वन्ति। तादृशः अत्र दृष्टान्तो न। अचेतनवतामेव पततां दृष्टान्तः वक्तव्यः। कुतः? अचेतनवतां पतनं यद् उक्तं तत् सदृशो दृष्टान्तः वक्तव्यः। मम तु अथवा एवं प्रमाणं वृक्षाग्रादिव पततां यथा सचेतनत्वं भवति न तथा इति वक्तव्यं। व्यतिरेको दृष्टान्तः किमिति? वृक्षाग्रादिव पततां यथा सचेतनत्वं न तथा व्यतिरेको दृष्टान्तः कृते अत्र मुद्गराद्यभेदानां यथा तथा भवति इति। व्यतिरेक अतएव पृष्टं व्यतिरेकदृष्टान्तो वा समानदृष्टान्तो वा इति। परन्तु पततामिति पदेन परन्तु समानदृष्टान्तः तादृश व्यतिरेकदृष्टान्तेन प्रकृत उपोद्बलकत्वं कथं भवति? इदानीं किं तत्र विवक्षितं किं? पतताम् अविज्ञानवत्वं किल विवक्षितं। पतताम् अविज्ञानवत्वं यादृशम् एतादृशम् इति वक्तव्यम्। अन्वयदृष्टान्तः एव वक्तव्यः। अन्वयदृष्टान्ते वक्तव्यः। अत्र व्याख्याने स्पष्टीकृतं द्वितीयदृष्टान्तदाने किं बीजमिति? अवरोहतां जीवानां सर्वथा विज्ञानशून्यत्वम् अयुक्तं, तेषां चैतन्यस्वाभाव्या वृक्षात् पततामपि विज्ञानमात्रम् अस्त्यैव इत्याशङ्क्य उदाहरणान्तरमाह। प्रथमोदाहरणे किञ्चित् अस्वारस्यमस्ति इति कारणेनैव द्वितीयोदाहरणं। तर्हि सविज्ञानवत्वं भवति प्रथमोदाहरणे। वृक्षात् पततां सविज्ञानवत्वम् अस्ति इति कृत्वा नायं दृष्टान्तः युक्तः, अतः युक्ततरो दृष्टान्तः इति अयं सम्यक् तथा वक्तुं शक्यते। यथा च मुद्गराद्यभेदानां तदभिघातवेदनानिमित्तसम्मूर्छितप्रतिबद्धकरणानां स्वदेहेनैव देशात् देशान्तरं नीयमानानां विज्ञानशून्यता दृष्टा, तथा चन्द्रमण्डलात् मानुषादिदेहान्तरं प्रत्यवरुक्षतां सर्गभोगनिमित्तकर्मक्षयान् मृदित अब्देहानां प्रतिबद्धकरणानाम् अर्थात् अचेतनत्वम् इति।
अतः ते अपरित्यक्तदेहबीजभूताभिः अद्भिः मूर्छिता इव आकाशादिक्रमेण इमाम् अवरुह्य भूमिं जाति न इमां भूमिं अवरुह्य कर्मनिमित्तजातिस्थावरदेहैः संश्लिष्यन्ते प्रतिबद्धकरणतया अनुभूतविज्ञान एव। अर्थात् ते अनुशयिनः एतैः सह तेऽपि तिष्ठन्ति। ये तावत् भोगार्थमेव स्थावरादिभावं प्राप्ताः भवन्ति तैः सह अनुशयिनः अपि आगत्य तिष्ठन्ति। अनयोर्वैलक्षण्यं किम् इत्युक्तौ एते सविज्ञानाः भवन्ति, ते अविज्ञानाः भवन्ति। तेषां तत्र दुःखानुभूतिः तत्र नास्ति। स्थावरादिभावं प्राप्तानाम् अन्येषां तु तत्र दुःखाद्यनुभवः वर्तते इति वैलक्षण्यं प्रदर्शितम्। कर्मनिमित्तजातिस्थावरदेहे, कर्मनिमित्तजातिस्थावरं नाम स्थावरं जन्म। जातिस्थावरम् इत्युक्तौ कर्मणा तत्र फलरूपेण पापं कर्म अनुष्ठाय तत् फलरूपेण स्थावरं जन्म एव प्राप्नोति। अनुशयिनां तावत् दुःखभोगार्थं स्थावरजन्म न, अवरोहणार्थं स्थावरं जन्म। स्थावरजन्म न, स्थावरे संश्लेषः प्रतिबद्धकरणतया अनुभूतविज्ञान एव। अनुभूतविज्ञान एवञ्च प्रत्यवरोहताम् अविज्ञानवत्वमेव इति तु सिद्धान्तः। प्रतिबद्धकरणम् इदानीं ये चन्द्रमण्डलम् आरूढाः तत्र भुक्तभोगाः पतताम् अवसरे ते मूर्छिता एव पतन्ति। अन्ततः गत्वा एषः अभिप्रायः आयाति इव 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 यतोहि अहं पतामि इति जानन्ति चेत् पुनः चन्द्रमण्डलम् आरोढुं कोऽपि यत्नं न करोति, पुनः कष्टम् अनुभोक्तव्यं खलु। पुनः तद् इदानीं प्रयत्नरूपेण न, प्रयत्नरूपेण अस्माभिः न कृतं खलु। तथा न, इदानीम् इष्टापूर्तं दत्तं कर्म न करोति इति। इष्टापूर्तं कृत्वा भोगम् अनुभवन्ति।